श्रीमन्नारायणाय नमः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं श्रीनारायणाय नमः। ध्यानं समर्पयामि। अथ श्रीनारायणकवचं। राजोवाच। यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संज्ञयेदभय आगते पादयोर्जानुनोरोर्वो हृदरे हृद्यथोरसे मुखे शिरस्यानुपूर्व्यादो ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्ता मङ्गुल्यङ्गुष्ठपर्वसो न्यसेद्धृदय ओंकारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिशो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ते मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापा पाशान्दधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मस्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्द्रसिंहो सुरयोधपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराह रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणप्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमः समन्ताद्भगवत्प्रयोक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः। गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्धि निष्पिण्ध्यजितप्रियासे कोष्माण्डवैनायकयक्षरक्ष भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन्। त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयद् विषामघोनां हरपापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंश्रेभ्यो भूतेभ्योऽम्होभ्य एव वा। सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरिर्नाम रोपयानायुधानिनः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितो सुरयोथपान्। एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिः वृतो यत्र द्विजक्षयः। गगनान्यपतः सद्यः सविमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थीन्यादाय विस्मितः। प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः। कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्मा संनयेदभय आगते। पादयोर्जानुनोरोर्वो हृदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यादो ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्ता मङ्गुल्यङ्गुष्ठपर्वसो। न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्ते मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे। दरारि चरमासि गदेषु चापा पाशान् दधानोष्टगुणोष्टबाहु। जलेषु मां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्द्रसिंहो सुरयोधपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराः। रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणप्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः। देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमः समन्ताद्भगवत्प्रयोक्तं। दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः। गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्धि निष्पिण्ध्यजितप्रियासे। कोष्माण्डवैनायकयक्षरक्ष भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन्। धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन्। त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि। चर्मञ्छतचन्द्रछादयत् विषामघोनां हरपापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्योऽम्होभ्य एव वा सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरिर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दंशितो सुरयोथपान्। एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिः वृतो यत्र द्विजक्षयः। गगनान्यपतः सद्यः सविमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थीन्यादाय विस्मितः। प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संनयेदभय आगते पादयोर्जानुनोरोर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादो ओंकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्ता मङ्गुल्यङ्गुष्ठपर्वसो न्यसेद्धृदय ओंकारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिशो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतं। विद्यातेजस्तपोमूर्ते मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापा पाशान् दधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्द्रसिंहो सुरयोधपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराह रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रपातो धर्मावनायोरुक्रतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणप्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमः समन्ताद्भगवत्प्रयोक्तं दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजितप्रियासे कोष्माण्डवैनायकयक्षरक्ष भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयत् विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्योऽम्होभ्य एव वा सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरिर्नाम रोपयानायुधानिनः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसायेन दंशितो सुरयोथपान्। एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीर्भिः वृतो यत्र द्विजक्षयः। गगनान्यपतः सद्यः स विमानो ह्यवाक्षिराः स वालखिल्यवचना दस्थीन्यादाय विस्मितः। प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः। तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। राजोवाच यया गुप्तः सहस्राक्षः स वाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्। भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संज्ञयेदभय आगते पादयोर्जानुनोरोर्वो हृदरे हृद्यथोरसे। मुखे शिरस्यानुपूर्व्यादो ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्ता मङ्गुल्यङ्गुष्ठपर्वसो न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्ते मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे। दरारि चरमासि गदेषु चापा पाशान् दधानोष्टगुणोष्टबाहु। जलेषु मां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्द्रसिंहो सुरयोथ पारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराह। रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणः। नारायणप्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः। देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमः समन्ताद्भगवत्प्रयोक्तं। दन्दग्धिदन्धग्ध्यरिसैन्यमासो कक्षं यतावात सखो हुताशः। गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्धि निष्पिण्ध्यजितप्रियासे। कोष्माण्डवैनायकयक्षरक्ष भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन्। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन्। त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि। चर्मञ्छतचन्द्रछादयद् विषामघोनां हर पापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंश्रेभ्यो भूतेभ्योऽंहोभ्य एव वा। सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः। रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरिर्नाम रोपयानायुधानि नः। बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयत्। सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह। प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसायेन दंशितो सुरयोथपान्। एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः। योगधारणया स्वाङ्गं जहौ समरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिः वृतो यत्र द्विजक्षयः। गगनान्यपतः सद्यः सविमानो ह्यवाक्षिराः। सवालखिल्यवचना दस्थीन्यादाय विस्मितः। प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच। य इदं शृणुयात् काले यो धारयति चादृतः। तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः। त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। राजोवाच। यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान्। क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्। भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं। यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः। कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संनयेदभय आगते। पादयोर्जानुनोरोर्वो हृदरे हृद्यथोरसे। मुखे शिरस्यानुपूर्व्यादो ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादियकारान्ता मङ्गुल्यङ्गुष्ठपर्वसो। न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्ते मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे। दरारिचरमासि गदेषु चापा पाशान्दधानोष्टगुणोष्टबाहु। जलेषु मां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्द्रसिंहो सुरयोथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराह। रामोद्रिकोटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् धयशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणप्रहण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः। देवोपरहणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्योष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते। विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि। भ्रमः समन्ताद्भगवत्प्रयोक्तं दन्दग्धि दन्धग्ध्यरिसैन्यमासो कक्षं यथा वातसखो हुताशः। गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्धि निष्पिण्ध्यजितप्रियासे कोष्माण्डवैनायकयक्षरक्ष भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टेन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन्। त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मञ्छतचन्द्रछादयद् विषामघोनां हरपापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंश्रेभ्यो भूतेभ्योऽम्होभ्य एव वा। सर्वाण्येतानि भगन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरिर्नाम रोपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु नाशमुपाद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन ग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसायेन दंशितो सुरयोथपान्। एतद्धारयमाणस्तो यं यं पश्यति चक्षुषा पदा वा संस्पृशे सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हि चेत्। इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिः वृतो यत्र द्विजक्षयः। गगनान्यपतः सद्यः सविमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थीन्यादाय विस्मितः। प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणकवचं श्रीनारायणार्पणमस्तु। ॐ श्रीनारायणाय नमः।